गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम्। ॐ हंसहंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। ॐ नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतय उमापतये पशुपतये नमो नमः। ॐ ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम्। ॐ भूर्भुवः सुवः। ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ निधनपतये नमः। निधनपतन्तिकाय नमः। ॐ ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। शर्वाय नमः। शर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम्। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरे एभ्योऽथघोरे एभ्यो घोरघोरतरेभ्यः सर्वे एभ्यः सर्वसर्वे एभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधेत्तमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। ॐ शन्नो मित्रः संवरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुं स्वस्तनूभिः यशमद्देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ यश्छन्दसां वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया आस्पृणोतु। अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जुह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवं ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। ॐ तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। ॐ मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्वेर्न सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगुं रजः मधोद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वेर्गावो भवन्तु नः। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय। मृत्योर्मामृतं गमय। ॐ शान्तिः शान्तिः शान्तिः। यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः। तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः सदाशिवो। ॐ शान्तिः शान्तिः शान्तिः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं कर्वावहै तेजस्विनावधेतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ सहस्रशीर्षा तस्य मध्ये वह्निशिखा अणिरोर्ध्वा व्यवस्थितः। नीलतो यदमध्यस्थाद् विद्वल्लेखे वभास्वरा निवारशोकवत्वन्नी पीताभास्वत्यनुपमा। तस्या शिखाया मध्ये परमात्मा व्यवस्थितः। स ब्रह्मः स शिवः स हरिसेन्द्रः सोऽक्षरः परमस्वराट्। ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम्। ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। আমি দুর্গা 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 বলে মা যদি মরি, আমি দুর্গা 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 বলে মা যদি মরি, আখের দিনে না তারো কেমনে, আখের দিনে না তারো কেমনে জানা যাবে গো শঙ্করী। আমি দুর্গা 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 বলে মা যদি মরি। না সে গো ব্রাহ্মণ হত্যা করি ভ্রূণ, মা না সে গো ব্রাহ্মণ হত্যা করি ভ্রূণ, সুরপানাদি বিনাশ নারী। না সে গো ব্রাহ্মণ হত্যা করি ভ্রূণ, সুরপানাদি বিনাশ নারী। এসব পাতক না ভাবি তিলে কো, এসব পাতক না ভাবি তিলে কো, ব্রহ্মপদ মানিতে পারি। আমি দুর্গা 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 বলে মা যদি মরি, আমি দুর্গা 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 বলে মা যদি মরি। ও তুই সুখী জনে ও তুই সুখী জনের করিস পূজা, আর দুঃখীর করিস অযত। ওরে নিচুর কাছে নিচু হতে শিখলি না রে মন, ওরে নিচুর কাছে নিচু হতে শিখলি না রে মন। তুই সুখী জনের করিস পূজা, ভোলাব ও তুই সুখী জনের করিস পূজা, আর দুঃখের করিস অযত। ওরে নিচুর কাছে নিচু হতে শিখলি না রে মন, নিচুর কাছে নিচু হতে শিখলি না রে মন। লাগে নিজার পায়ে ধুলি, ওরে লাগে নিজার পায়ে ধুলি, কি নিবি তার চরণ ধুলি। ওরে লাগে নিজার পায়ে ধুলি, কি নিবি তার চরণ ধুলি। ওরে নয় রে সোনা ভোলা ওরে নয় রে সোনায় বনের কাঠে, ওরে হয় রে চন্দ। ওরে নিচুর কাছে নিচু হতে শিখলি না রে মন, ওরে নিচুর কাছে নিচু হতে শিখলি না রে মন। বৃথা তোর কৃচ্ছ সাধন, বৃথা তোর কৃচ্ছ সাধন, ওরে সেবাই নরের শ্রেষ্ঠ সাধন। ওরে মানবেরই পরম তীর্থ, ওরে মানবেরই পরম তীর্থ, ওই দিনেরই শ্রীচরণ। নিচুর কাছে নিচু হতে শিখলি না রে মন, নিচুর কাছে নিচু হতে শিখলি না রে মন। মতামতের তর্কে মত্ত, হ্যাঁ হ্যাঁ তুই মতামতের তর্কে মত্ত, আর আছিস ভুলে সরল সত্য। ওরে সকল ঘরে সকল নরে ভোলা ভোলা ওরে সকল ঘরে সকল নরে আছেন রে তোর নারায়ণ। ওরে নিচুর কাছে নিচু হতে শিখলি না রে মন, ওরে নিচুর কাছে নিচু হতে শিখলি না রে মন।